What about me?
ఉండి ఇస్తున్నాను. ఈ లైన్లో కాదు, ఈ లైన్ కాకుండా మీరు ఒక లైన్ వేసుకోవాలి. ఆ నలుగురు ఒక లైన్ వేయండి. అమ్మా ఇందులో కలుపుతా. ఆ నలుగురిని ఒక ప్రక్కన కూర్చోబెట్టి అక్కడ త్రావంచండి. అలా కూర్చోండి.
नारायणाय स्वाहा ओम माधवाय स्वाहा ओम गोविंदाय नमः अच्युताय नमः अनंताय नमः गोविंदाय नमः कृष्णाय नमः मधुसूदनाय नमः त्रिविक्रमाय नमः वामनाय नमः श्रीधराय नमः जयकेशाय नमः कुमाराय नमः दामोदराय नमः इंद्रशनाय नमः वासुदेवाय नमः प्रद्युम्नाय नमः रुद्राय नमः पुरुषोत्तमाय नमः धौम्याय नमः नारदनाय नमः अच्युताय नमः जनार्दनाय नमः उभयेन्द्राय नमः हरे श्री कृष्णाय नमः श्री कृष्ण परब्रह्मणे नमः विजय साधनाम देश धर्मस्मे जरुणवानाम देश धर्मों जलस्कम धर्ममाना श्याम स्थिर धर्मशील आयुरारोग्य ऐश्वर्या हुच्चुम धर्मार्थकाम मोक्ष चतुर्विधा प्रदुषा सुचितम त्रिशक्ति महालक्ष्मीदानुग्रहस्मय श्री देवी शरणवरात्र महोत्सव में आरंभादासन ब्रह्मवेद मध्ये अष्टमी सोनाय भगवतन केना बाला कन्या सुहास रचना करिष्ये निर्मुखन अजय भी दक्कन को डक्को पूछन अरुणगिरणजाले रञ्जितासापकाशा विधुरजमणीता पुस्तकाभिधस्ता इदरगणमनाढ्या भूलगलहारसंस्था निवसतमलिबाला नित्यकल्याणशीला साङ्गश्रीबाला त्रिपुरसुन्दरी मावाहयामि स्थापयामि पूजयामि ओम दुर्गे चुनाहरसभेदवशालिंगस्ते प्रधानपदे विजुभानदाये दारिद्र्यगमयहारिणा पदन्या सर्वोपकारणाय सदा प्रयुक्ता कौमारे मावाहयामि स्थापयामि पूजयामि ओम जातवेदसे सुनवाङ्गसो महाराज
जातवेदशनवामसोपराजयतोरितः वेदः सरः परशुदरिदुर्गान् विश्वानावेव सिद्धन्तुरितात्तिज्ञैः शैलपुत्रे मावाहयामि स्थापयामि पूजयामि शैलपुत्रे मावाहयामि स्थापयामि पूजयामि तामज्ञवर्णान् तपसाज्वलन्तीं वैरोचनीं कर्मफलेषु युक्तां दुर्गां देवीं शरणमहं प्रपद्ये सुतरसि तरसे नमः ब्रह्मचारिणे मावाहयामि स्थापयामि पूजयामि तामज्ञवर्णान् तपसाज्वलन्तीं वैरोचनीं कर्मफलेषु युक्तां दुर्गां देवीं शरणमहं प्रपद्ये सुतरसि तरसे नमः चतुर्घण्टे मावाहयामि स्थापयामि पूजयामि स्थापयामि पूजयामि अग्ने त्वं कारयानव्यो अस्मान् स्वस्तिभरदुर्गान् विश्वाः भूस्तपृथ्वे बहुलान पूर्वे भवतो गायतनयान संयो कूष्माण्डमावाहयामि स्थापयामि पूजयामि विश्वानिनो दुर्गः जातवेदस्सिन्धन्ननावादलिदादिवर्षे अग्ने अत्रिवन्मनसा गृणानोऽस्माकं बोध्यविजातनूना स्कन्दमाते मावाहयामि स्थापयामि पूजयामि सनः परुषदति दुर्गानि विश्वाख्यापत्येव अधिदुरिताच्चित्तिः कात्यायने मावाहयामि स्थापयामि पूजयामि यत्नोषिकमेभ्यो अर्थरेषु सनाश्च होदानव्यश्च सत्सु स्वाञ्चाग्ने तदवं विप्रयस्वात्मभ्यश्च सौभगमागिदुस्वा कालरात्रि मावाहयामि स्थापयामि पूजयामि योभ्यश्चन्दनेन ज्ञायुषा च भयेन च प्रजया पशुभिः पुष्कराक्षं यथात्ये देवताः अष्टमं बहु महागौरी मावाहयामि स्थापयामि ॐ योभद्यस्तन्थलेन ध्यायुषा च बलेन च गणसञ्चरेव नागस्य पृष्ठमभिजन्मसानो वैष्णवेल्लोक इह पादयन्तः अष्टमं महागौरी मावाहयामि स्थापयामि पूजयामि गात्यायनाय विद्महे कन्याकुमारि धीमहि तन्नो दुर्गे प्रचोदयात् नवं सिद्धरात्रि मावाहयामि स्थापयामि पूजयामि इति नवदुर्गाः प्रकीर्तिताः इत्यावाहयेतु अष्टलक्ष्म्याः देवता स्थापयामि हि ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्राभ्यर्वयीं लक्ष्मीं जातवेदोपमावाहः आदिलक्ष्मी मावाहयामि स्थापयामि पूजयामि जातवेदो लक्ष्मीमनपगामिनीं यस्याभ्यर्ण्यं विद्यायं कामस्वं पुरुषाणः धान्यलक्ष्मी मावाहयामि स्थापयामि पूजयामि अश्वपूर्वा प्रथमध्याम् अश्वराजप्रबोधनेन्द्रियं देवेवोपय निर्मा देवेति सदाम् धैर्यलक्ष्मी मावाहयामि स्थापयामि पूजयामि प्राकाराभान् वन्दे दुष्टान् दर्पयन्ते वन्दे स्थितां वन्दवर्णान्तामिहोपयेन्द्रियो गजलक्ष्मी मावाहयामि स्थापयामि पूजयामि प्रभाताय यथा कुलन्तेन्द्रियं लोके देवदुष्टामुदारान्तां पत्नीमें शरणमहं प्रपद्ये पुष्पेर्मेण स्थितां भानुडे लक्ष्मी मावाहयामि स्थापयामि पूजयामि आदित्यवर्णे तपसोदयाजो वनस्पतिस्तव वृक्षोतबिल्वहारस्य फलाय उपदानगन्धरायान्तरायाष्टमाभ्या लक्ष्मी विजयलक्ष्मी मावाहयामि स्थापयामि पूजयामि देवसखकीर्तिश्च बलिराजः प्रादुर्भूतोऽग्निराज्येर्लिङ्गेर्तमुद्यग्रहामहे लक्ष्मी मावाहयामि स्थापयामि पूजयामि ज्येष्ठामलक्ष्मीर्नाशयाम्यहम् अभूतपदवृद्धेषु सर्वानिर्णवमे गुरः लक्ष्मी मावाहयामि स्थापयामि पूजयामि द्यावाहया ॐ ब्राह्मी स्वर्णसमाराध्य भगधर्मविभूषिता
अक्षमाला भयेदन्ता गुण्डिके ददतीकरैः ब्राह्मेण वाहयामि स्थापयामि पूजयामि शिखं वर्षं हस्ते जवरकं शृगालकं विप्राणं चन्द्रगौराङ्गं महेशं भावयेत् शुभं माहेश्वरेण वाहयामि स्थापयामि पूजयामि कुलखट्वाङ्गदण्डाङ्कुशां महतीं कराम्बुजैः इन्द्रगोपार्णां ध्यायेत् कौमारी करुणालयाः कौमारीं वाहयामि स्थापयामि पूजयामि हरिशङ्खकपालानि घण्टाचकरपङ्कजैः विप्राणं वैष्णवीं ध्यायन् नीलमेघ समप्रभाः वैष्णवीं वाहयामि स्थापयामि पूजयामि हलं च कुशलं दोर्भिर्दधानं खड्गखेटकैः वाराहीं भावये सिद्धिः मन्दनाद्रिसमप्रभं वाराहीं वाहयामि स्थापयामि पूजयामि ओमराङ्कुशसत्प्रज्ञ विद्युद्युक्तकरां भुजाम् इन्द्राणीं भावयेत् मन्त्री नीलवर्णसुभाषिताम् इन्द्राणीं वाहयामि स्थापयामि पूजयामि धारयन्तीं शूलखड्गो कपालं सुश्रिरः करैः चामुण्डा शिरोवर्णं च मुण्डमालापतां स्मरेत् चामुण्डा वाहयामि स्थापयामि पूजयामि अष्टलक्ष्म्याः अष्टमातृकामावाहयामि स्थापयामि पूजयामि सहस्रनाम्ने पुरुषार्थास्पदे सहस्रकोटियुगधारिणे नमः नमो स्मरन्ताय सहस्रमूर्तये सहस्रपादाक्षिजोरवाहवे सहस्रनाम्ने पुरुषाय शाश्वते सहस्रकोटियुगधारिणे नमः नमो स्मरन्ताय सहस्रमूर्तये सहस्रपादाक्षिजोरवाहवे सहस्रनाम्ने पुरुषाय शाश्वते सहस्रकोटियुगधारिणे शरणं पवित्रं विदतं पुराणे येन बोधस्तरतिष्ठुतानि तेन पवित्रेण शुद्धेन बोधा अजपापानमरादिन्तरेम सन्तद्वारान्तराधरयान् नित्यपुष्टाङ्गरीहिणे ईश्वरेषु सर्वभूतानां तामिहोपक्वये श्रियो अर्चन प्रार्चन प्रियमेधासो अर्चना अर्चन्द्रपुत्रका उदपुरुण्णषड्वत्सरा कुङ्कुमंशोफनन्दव्यो सर्वदा मङ्गलप्रदं धारयेनेव शुभदं शान्तिरस्तुतिदामङ्गलेरियं वधूर्वागं समेत पश्यता सौभाग्यमस्येदद्वायाधास्तं विमलेन प्राञ्जनन्द्रैकगतं जातकं शिववत उपरि नमाञ्चेते वर्तते फलाय मयि पर्वतपूरुषं मयि पर्वतमर्पतं मयि पर्वतभेदजं मयि पर्वत आयुषं त्रैककुदेनाङ्गे प्रतिष्ठेस्तो देवतानां मामादन्तात्तं युगमवो स्मरन्ताय सहस्रमूर्तये सहस्रपादाक्षिजोरवाहवे सहस्रनाम्ने पुरुषाय शाश्वते सहस्रकोटियुगधारिणे नमः अप्सरस्यो गन्धो गन्धर्वेषु जयज्ञतः दैवो यो मानसो गन्धः समागन्धस्वरभिर्दुषदाम् ॐ याजाता ओषधयो देवेऽस्मस्त्रियुं पुरान्यो पुरुषामानोषधन्धावानि भक्तनाथो अम्बखावानि सहस्रमुसहोरुहः अथारिणक्रत्वो योजनिमं मे अगणन्वदा पुष्पावतेर्प्रसोवतेर् फलनेन फलावता इव हरिद्वरेर्वेदः पारयितवः ओषधेर्यमातरस्तत्त्वो देवीरुपप्रदे प्रभानोऽधिविघ्नधीर्धर्मश्चादयमानाः अश्वत्थेवो निषदनं वर्णेवो वसतिः कृतः भारद्गिरासभयत्सनवधपूरुषं वदहं वाजयन्निमा ओषधीर्हस्त आदस्ते आत्मायक्ष्मस्य नश्यति पुरादेव मृभोजथा सङ्गच्छन्त राजानः समितामिव उच्यते भुजग्रक्षो हामीव जातनः कर्णाटको मातार्थायो यज्ञस्तसङ्कृते स्तनयनामयति निष्कृता अन्यावत्वन्यान्यस्यापावतः सर्वा ओषधे संविदानां मे प्रापदावदः चुष्मा ओषधीनाङ्गावो गोष्ठादिवेदते निष्क्यन्ते नामात्मानन्दमपूरुषाति विश्वाः परिष्ठास्तेन इव पदवक्रमुः ओषधय प्रालुच्यमुर्यत्किञ्चतनु
वागोरवः हस्त आदस्तुरात्मानञ्जाविजः यक्ष्मं चिदाधन्तामुग्रो मध्यमधीरिवा यक्ष्मं प्रपदस्येन किकितीविना सानुं वातस्य ध्राज्या साकर्णश्रयालया स्वागते गोसो भगते गोश्चयन्ति उदोजसम् आविश्य सर्वा ओदते रत्ना अरिष्टदाले फलिनीर्या अफला अपुष्पायाश्च पुष्पिणी बृहस्पतिः प्रसोदास्तानो मुञ्चन्त्वगोहदः ओषधयः सोमराज्ञे प्रविष्टाः पृथ्वी मनो आसान्त्वमस्युत्तमा प्रणोति वातमे सुमा पतन्ते रवदन्ति वोषधयः परीयञ्जीवमश्नवामहेन धरिष्याति पूरुषः याश्चेदमपशन्वन्ति याश्च दूरं परागताः इह सङ्गत्यताः सर्वा अस्मै सन्धत्तभेभयो आगोरिषद्धनिता यस्मै चाहङ्खना विवः विपच्चदश्वदस्माकमो सर्वमस्मनाकरोषधयः संवदन्ते सोमेन दाराज्ञा यस्मै करोति ब्राह्मणस्तगो राजन् पारयामसे दिवस्तरि प्रथमज्जज्ञे अग्निरस्मद्वितीयं परिजातवेदा तदीयमत्स्यतमनाजस्रमिन्थाननेरञ्जरते स्वाधी वादे अग्ने त्रेधात्रिजातविद्वापे सत्त्वविभृतं पुरुत्रा विद्मादे नाम परमं गुहायद्विद्मादमुत्संयता जगन्था त्रेत्वा प्रमदा अक्षुन्तं प्रदक्षा ईने दिवो अग्र ऊधन्नो तदीये द्वारधिरस्थिवागुधवृतस्य योनो महिषा अहिन्वन् स्तनयज्ञवत्यो क्षामालेर्हद्वीरुधस्तमञ्जसन्योर्ज्ञानो विमिथो अक्षयदारोदसे फारुणाभाद्यन्तः पापो अर्धस्वमेधावर्ते श्वज्ञकृतो विधायि यर्तिथोमवरुषं परिप्रदक्षोक्त्रेण ज्योतिषाद्यामिनक्षरस्य केतुर्भुवनस्य गर्थ आरोदसी अमृणाच्चायमानः वीरुञ्चिदत्तिमभिनत्परायञ्जनाय अग्निविरचन्दपञ्चामुदालो धरुणोदयीत्मां मनीषाणां प्रार्पणस्वमगोमा स्वनुस्राजो अप्सुरादा विभात्यग्र उषसा विधानः अद्य गुणबद्धद्रजो देवो वन्दे मघृतवन्तमग्ने प्रदन्नय प्रदरां वस्यो अच्छाभिद्युम्नं देवभक्तैर्विष्ठा प्रियसूर्ये प्रियो अग्नभवाद्युज्जातेन पीनदनुज्जनत्वैः यजमानानुद्योन्विश्वावसो निर्धरे मार्याणि यादाद्रविणमिच्छमाना व्रजङ्गो मन्तामुषिजो विववृः अग्निरमतो अभवद्गयोभिर्यदेरन्द्रियौरदनयच्छुरेता अग्नेरायर्दमस्य प्रभोदो भूयामदे सुक्षितयश्चवस्वः विश्वायश्च रजनीरभ्यासावादेषु साधः गमोदत्यो अद्भुतो दाता वाजस्य गोमदः क्षान्नाय वशान्नाय गोमपृष्ठाय वेधते सोमैर्विधेमाद्रये आयतो नो अस्यत्वदत्तादिग्रे अग्निर्जलशाच्मान्नो सत्वन्न ऊर्जन ऊर्जिं धाराजे पदेरवृगे क्षेत्यन्दः आयोगो शिववदा आधुवर्जमिषं जनः आरे बाधस्मरुत्सुना अस्ते वर्तस्वीर्यौ तत्पोषको महिमये पापकरोदिशा मन्त्रजा देवजिह्वया आदेवान् वक्षयक्षया पापकदि दिवोक्ते देवागो इहावः उपयज्ञगो हविष्टनः श्रुतिव्रतदमश्रुतिर्विप्रश्रुतिः पविः श्रुतिरोजदाहुजः यज्ञेषुतयस्तवजुप्राप्राजुन्दैरदयस्यो दीर्घुष्यच्चयः
पुनन्तु विश्वायवः जातवेदः पवित्रवदु पवित्रेण पुराहिण शुक्रेण देवदीत्यजो अग्ने प्रस्वाप्रस्फोरत चित्ते पवित्रवर्जिषे अग्ने विदधमन्तरा ब्रह्मदेव पुरीमहे उभाभ्याम् देवदविदः पवित्रेण तवेदजा इदं ब्रह्म पुरीमहे वैश्वदेवी पुरजे देव्यागादु इसके भक्ति सर्ववेदपृष्ठाः तजामदन्तस्य धमाभ्येषु वयक्कुस्यामपतजोरजीनां वैश्वानरो रश्मिभिर्मा पुनादु प्रातः प्राणेन जलोपजो भूः दियावा पृथिवी वयगापजोभिः अदावरे यज्ञजे मा पुरेदां बृहद्भिः सविदस्रुभिः वरदिष्ठैर्देववन्दभिः अग्ने रक्षैः पुनाहिव येन देवा अपरदा येनापो दिव्यङ्गजः येन दिव्येन ब्रह्मणा इदं ब्रह्म पुरीमहे यः पावमानीरध्येते ऋषिभिः सम्भृतमूलदोः सर्वमूलभूतपुष्णादि उदिब्रह्मादविश्वः पावमानीर्यो अध्येते ऋषिभिः सम्भृतमूलदोः तस्मै सरस्वती दुहे क्षीरमोदर्पिर्मधूतकम् पावमानैर्स्वस्त्ययने सुसुखाहि वयस्पतिः ऋषिभिः सम्भृतोरथः ब्राह्मणे सुमृतमोहितं पावमानैर्दशन्वरः इमं लोकमथोऽहं पामां समर्थयन्तनः देवैर्देवैः समाप्नुताः पावमानैर्स्वस्त्ययने सुसुखाहि हृदश्चितः ऋषिभिः सम्भृतोरथः ब्राह्मणे सुमृतमोहितं येन देवाः पवित्रेण आत्मानं पुरवेददाः तेन सहस्रधारेण पावमान्यः पुरन्दव प्राजापत्यं पवित्रमोः शतोऽभ्याममोहिरन्वयं तेन ब्रह्मविदो वयं पूरं ब्रह्मगुणेमहे इन्द्रस्वनेदे धावा गुणादो सोमस्वस्या वरुणः समीच्या नमो राजा प्रवृणाभिर्पुनादु वा यादवेदामोर्जयन्त्या पुनादो सुमङ्गलीर्यं वधूरिमा गोदमेन पश्यता सौभाग्यमस्ये यत्रायाधास्तं विपरेतना ओम श्री महागणाधिपतये नमः। आ ब्रह्मलोकादाशेषादालोकालोकपर्वतात् ये वसन्ति तुजा देवास्तेभ्यो नित्यन्नमाभ्यहम्। ओम नमो ब्रह्मादिभ्यो ब्रह्म विद्या संप्रदाय कर्तृभ्यो वंशर्षिभ्यो नमो गुरुभ्यः। सर्वोपप्लवित प्रज्ञान घन प्रत्यगतो ब्रह्मैवाहमस्मि सोऽहमस्मि ब्रह्माहमस्मि अहमस्मि ब्रह्मा अहमस्मि नारायणं पद्मं वशिष्ठं सचिन्द्रतत्पुत्रवरासं च व्यासं सुगन्धवडवतं महान्तं गोविन्द योगेन्द्रवदाशिष्यं श्रीशङ्कराचार्यवदाश्रवं तन्त्रोदकं वार्तिककारमन्यानस्मद्गुरुं सन्ततमानतोऽस्मि। गुरुब्रह्मा गुरुर्विष्णु गुरुदेवो महेश्वरः गुरुसाक्षात् परब्रह्म तस्मै श्रीगुरवे नमः। श्रीनादादिगुरुत्रयं गणपतिं पीठत्रयं भैरवं चित्तवं वडकत्रयं पदेवं दूतीक्रमं मण्डलम् वीराद्वैतचतुष्कषष्टिनवकं वीरावली पञ्चकं श्रीमन्मालिकमन्त्रराजधैकं वन्दे गुरोर्मण्डलम् वन्दे गुरुपदत्वं भवान् माधवगोचरं रक्तशुक्लप्रभामिश्रमदैत्यैत्रिपुरं
सदाशिवसमारम्भां शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्परा नारायणसमारम्भां व्यासशङ्करमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम् अखण्डमण्डलाकारं व्याप्तं येन चराचरं तत्पदं दर्शनं येन तस्मै श्रीगुरवे नमो नमः। मातर्मे मधुकैडभग्नमय्य प्राणापहारोद्यमे हेला निर्मितधो प्रलोचनवले हे चण्डमुण्डार्दिनि निःशेजे कृतरक्तबीजनुजे नित्येन सुम्बापहे सुम्बन्तं श्रीनाथया सुदुरितं दुर्गे नमस्तेऽम्बिके सौवर्णाम्बुजमध्यगां त्रिनयनां सौदामिनी सन्निभाम् शङ्कञ्चक्रवरापयान्नदर्देमिन्दो कलाभिप्रदे ग्रेवेयङ्गजहारकुण्डलधरा माखण्डलाज्ञैस्तुता ध्यायेद्विद्यनिवासिनीं सतुकीं पार्श्वस्थमज्जाननां शङ्कारिजापधरभन्नगरां त्रिनेत्रां दिग्मयधरां सुवलयमृसत्किरीटा योमहस्तितां धुरदुर्जनतां दुर्गां दूर्वाणिवां दुर्जवर्गहरां नमामि महालक्ष्मी महाकाली महागण्यां सरस्वती अष्टादशभुजां देवीं सुम्बासुरनिबर्हिणीं यानन्दा मधुकैडभग्नमहिमा या चन्द्रमुण्डार्थिनी या माया महिषासुरक्षयकरी या रक्तबिन्दुग्रहा या शातुम्बरसुम्बसंज्ञमदिनी या दैत्यनिर्मूलिनी सा देवी महाराज्य दक्षिणभुजा चिन्ति जगच्चम्बिका खड्गञ्जत्रगदेशुजा पपरिगां शूलं कुसुन्दीं सरा सत्तं ददते करैस्तरणयना सर्वाङ्गपूजावृता नीलास्मज्जुतिभास्यपादहृदिकां सेवे महाकालिकां यामक्षोर्गपते हरो कमलजोऽन्तुं मधुकैडवम् अक्षस्रक्परयोगदेशुवृजं पद्मन्नरः पुण्डिकाः दण्डं शक्तिमसिद्ध्यधर्मजलदं खण्डागुराभाजनम् शूलं पाशुसुदर्शने ददते हस्ते प्रसन्नाननः देवै देवं वन्दने मे महालक्ष्मी सरोजस्थिता घण्टासूरहलानि जङ्गमसरे चक्रन्दरसायका हस्ताब्जेतवदे गणान्तवदस्तीतां सुकुल्यप्रभां गौरी देहसमुद्भवां त्रिजगतामाधारभूता महा पूर्वामत्र सरस्वती मनपदे सुखार्तिरञ्जार्दिनी ऋषुरुवाच देव्या हरे तत्र महासुरेन्द्रसेन्द्र सुरावैन पुरोगमास्ता कात्यायिनी विकासिवक्रास्तु विकासदाता देवी प्रपन्नाति हरे प्रसीद प्रसीद मातो जगदोऽखिलस्य प्रसीद विश्वेश्वरि पाहि विश्वं तमेश्वरि देवचराचरस्य आधारभूता जगदस्तमेका महेश्वरो यतस्थितासि अपां स्वरूपस्ततया त्वयेत दाप्यायते कृष्णभञ्जवीर्ये त्वं वैष्णवी दत्तिरनञ्जवीर्या विश्वसबीजं परमाश्रिमाया त्वं वै ॐ विश्वसबीजं परमाश्रिमाया त्वं वै प्रसन्ना भूमुक्तिहेतुः इत्या समस्ता नवदेव वेदा श्रियं समस्ता सकलादिगत्सु त्वयेकया पूर्णतमं मयि तत्काते स्तुतिस्तव्यपरा पुरोक्तिः सर्वभूतयदा देवी स्वर्गमुक्तिप्रदायिनी त्वं स्तुतसुतयेका भवन्तपरमोक्तया सर्वस्य बुद्धिरूपेण जनस्य हृदि संस्थिते स्वर्गापवर्तते देवी नारायण नमोस्तुते कलाकाष्ठादिरूपेण परिणामप्रदायिनी
विश्वस्योपरतो सत्यनारायण नमोस्तुते सर्वमंगलमांगल्ये शिवे सर्वार्थसाधके शरण्ये त्र्यंबके गौरी नारायण नमोस्तुते सृष्टि स्थिति विनाशानां सिद्धभूते सनातने गुणाश्रये गुणमये नारायण नमोस्तुते शरणागत दीनार्तपरित्राणपरायणे सर्वस्यादिहरे देवी नारायण नमोस्तुते हंसयुक्त विमानस्य ब्रह्माणि रूपधारिणी औसाम्बक्षरिगे देवी नारायण नमोस्तुते त्रिशूलचन्द्राहतरे महावृषभवाहिनी माहेश्वरी स्वरूपेण नारायण नमोस्तुते मयूरकुक्कुटवृते महाशक्तिधरे नखे कौमारी रूपसंस्थाने नारायण नमोस्तुते शङ्खचक्रगदातां गृहीत परमायुधे प्रसीद वैष्णवी रूपे नारायण नमोस्तुते गृहीतोग्रमहाचक्रे दंष्टो धृतमसुन्दरे वराहरूपेण शुभे नारायण नमोस्तुते ऋषिरूपेण ओग्रेण हस्तुं तेज्याकृतोद्यमे त्रैलोक्ये त्राणसहिते नारायण नमोस्तुते किरीटमहावज्रे सहस्रनयनोज्ज्वले रुद्रप्राणहरेन्द्रे नारायण नमोस्तुते देवदूतस्वरूपेण हरदैत्यमहाबले घोररूपे महाकाले नारायण नमोस्तुते दंष्ट्राकरालवदने शिवमाला विभूषणे चामुण्डे मुण्डमथने नारायण नमोस्तुते लक्ष्मी लज्जे महाविद्ये श्रिते पुष्टिसुते ध्रुवे महारात्रि महामाये नारायण नमोस्तुते वेदे सरस्वतीवरे भूदिवा प्रभुदामसि नीते त्वं प्रसीदेते नारायण नमोस्तुते सर्वस्वरूपे सर्वेदे सर्वदत्तिरवन्तुते भयज्ञश्राहिनो देवी दुर्गे देवी नमोस्तुते ये सत्ते वदनं सौम्यं लोचनत्रयभूषितं पातुनः सर्वभीतेभ्यः नमोस्तुते ज्वालाकरालमत्युग्रमशेषसुरसूदरं त्रिशूलपात्रोद्भिदे भद्रकाली नमोस्तुते येनस्तदैत्यतेजां सुध्वनया पूर्यया जगतो काकण्डापातनो देवी पापेभ्यो न सुतानि वा आसुरास्त्रवसापट्टैत्यदस्तेवरोज्ज्वलः सुभायो कट्वो भूतो चिन्तिके त्वानदावयम् रोगानशेषानपहं सुदुष्टा रुष्टादुकामान् सकलानभीष्टा त्वामाश्रितानान्नवकन्नराणां त्वामाश्रितायां प्रीतां प्रयान्ति एतत्कृतं यत्कथनं त्वया च धर्मादुषां देवि महासुराणां रूपैरणैकैर्बहुधात्ममूर्ते कृत्वाम्बके तत्प्रवरोधकान्य विद्यादिशास्त्रेषु विवेकदीपेष्वाच्च शिवाच्चेषु चकात्वरन्यः मम त्वगते दिवहन्तकारे विभ्रामयज्ञा ततदेव विश्वम् रक्ष्यांसि यत्र विशासनागा यत्रादयो तस्य बलानयत्र दावानलो यत्र दाप्तिमध्ये तत्रास्थिता त्वं परिभासि विश्वम् विश्वेश्वरत्वं परिभासि विश्वं विश्वात्मिकाधारयसीति विश्वम् विश्वे समत्या भवति भवन्ति विश्वाश्रया त्वयि देवी प्रसीद परिवारेणोरवीते नित्यं यदा सुरवदा ततुदैव सत्याः पापानि सर्वजगतां प्रथमं नियासु उत्पातपाकजनतोच्च महोपदर्गान् प्रणतानां प्रसीदत्वं देवी विश्वार्थिहारिणी त्रैलोक्यावासनामेज्य लोकानां वरदा भव देवी उवाच वरदाहं सुरगण वरयं मनसेच्छदा तमृणत्वं प्रयच्छामि जगतामुपकारकं देवावूचुः सर्वाबाधां प्रथमं त्रैलोक्यस्याखिलेश्वरी एवमेतत्मया कार्यम् अस्मद्वैरिविनाशनो देवी उवाच वैवस्वन्तरे प्राप्ते अष्टाविंशतमे युगे
सुम्बन सुमय सेवान्य उत्पत्स्येते महागरो नन्दगोपा गृहे जाता यशोदा गर्भसम्भवा तदुस्थो नाशिष्यामि विद्याचलनिवासिने पुनरप्तरौद्रेण रूपेण पृथिवीतले अवतीर्यानिष्यामैव प्रजुतां सुद्राक्षराः भक्षयज्ञानग्रामैप्रजुतां महासुराः रक्षदत्ता भविष्यति जालिमे कुसुमोपमा ततो मां देवतारुष्ये मध्यलोके च मानवाः सुवन्तो व्याहृष्यन्ते सततं प्रष्टदन्तिका भूयज्ञानवार्यक्ष्य मनावस्यामनं वसे मुनभिः संस्थिता भूमौ सम्भविष्यामि योनिजा ततस्ततेन नेत्राणां निरीक्ष्यामि यनं मुनिं कीर्तिश्चन्द्रमरुदां साक्ष्ये विद्वान् ततः ततो हामग्रलोकामात्मदेहासमुद्भवै परियानुसुरारागैरावृष्टे प्राणतारकैः श्यामं परिविक्षादन्तदा याश्यं यः भवे तत्रैव जानिष्यामि दुर्गमाक्षं महासुरम् दुर्गा देवी दुर्व्यातं धर्मेण भविष्यति पुनश्यामि यदा देवं रूपं कृत्वा हिमाचले राज्ञां विभक्षयिष्यामि मुनिनाख्यानकारणात् तदा मां मुनयः सर्वे स्तोष्यज्ञा न प्रमोक्षया देवा देवी दुर्व्यातं धर्मेण भविष्यति यदा ऋणान्त्रैलोक्ये महाबाला करिष्यति तदा अहं ब्राह्मणो रूपं कृत्वा सिद्ध्यैषं पदम् त्रैलोक्यसिद्धार्थाय वतिष्यामि महासुरम् ॐ नमः शिवायै नमो देव्ये महादेव्ये शिवायै सततं नमः नमः प्रकृत्यै भद्रायै नियता प्रणतास्मदा रौद्रायै नमो नित्यायै गौर्यै दात्रे नमो नमः दोषाय चन्द्रूपिण्ये सुखाय सततं नमः कल्याण्ये प्रणदाबुद्ध्ये सुख्ये कुर्मो नमो नमः नैऋत्ये भूतां लक्ष्मे सर्वाण्ये ते नमो नमः दुर्गाय दुर्गपालाय ताराय सर्वकार्यै शास्त्रे तदेव कृष्णाय धूम्राय सततं नमः आते सौम्यादिरौद्राय नतास्तस्यै नमो नमः नमो जगत्प्रतिष्ठाप्रिये देव्यै कुर्ये नमो नमः या देवी सर्वभूतेषु विष्णमायेति संयुता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु चेतनस्य विधीयते नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु बुद्धिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु निद्रारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु क्षुधारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शक्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु कृष्णारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु जातरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु लज्जारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु श्रेष्ठारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु कान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः
या देवी सर्वभूतेषु लक्ष्मीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु वृद्धिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु स्फूर्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु दयारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु तुष्टिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु भ्रातृरूपेण संस्थिता नमस्तस्यै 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 नमो नमः इन्द्रियाणामधिष्ठात्री भूतानां भूतेषु तस्यै व्याप्तिदेवे नमो नमः वैष्णवत्रया सुरेन्द्रयशुदेवरा दानस्वहेतरेश्वरे दुभानमत्राण्यवहन्तुयामः यातां प्रपञ्चोतिदैत्यदामिदेहनाभिराजसुरै नमस्ते यावदानुदाक्षणैवान्तरा सर्वावदवनवनकरमोऽभिमे ॐ शान्ति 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 ॐ नमः शिवाय धौर्वेर्योक्तचतुर्भिस्फटिकमयेन ददानः हस्तेनेकेन पत्रं सीतामपितसुखं पुस्तकं च परेण वासकुन्देन्दुसङ्गस्फटिकमणिनिभावासमानसमान स्वामे वाग्देवतेयं निवसतु वदे सर्वदा सुप्रसन्नः ॐ नमः सिद्धिकायै राजोवाच कलय सर्वज्ञ भूयः किञ्चिदनुत्तमम् तत्त्वमेतस्य सर्वस्य येन सिद्धिरवाप्रियते ऋषिरुवाच भूयः शृणुमहाभागा देवे माहात्म्यमुत्तमम् वीरायेण देवस्यायां रुद्रमो नृपनन्दनः दृष्ट्वा शुम्भं विनिहतं दारुणं देवकण्टकम् आजग्म परमानन्दं ब्रह्मा विष्णुमहेश्वराः देवी स्तुवत्समादाय देवास्तल्लक्षसंयुताः आज्ञामादाय देवेश कर्तुं दर्शनमादरात् भक्तानिर्गुणसाख्यात् पुष्टवो प्रणतां शिवा लोकानां विहितात्तैवया देवी संस्थिष्य भासिवा ब्रह्माण्डस्वरे लोकं लक्ष्मी लोकं जनार्दनः स्वोक्तं च महाराज्या संयमस्वयमब्रवीत् ब्रह्मोवाच राजां पुराणीं सुगरां चतुर्भुजां पुस्तकमक्षरारिणीं वराभयाभ्यां मनसोऽभिहस्तां नमामि तां जाड्यजराविदापिनीं सरस्वतीं मनोमि वाचां वचप्रदां भवरादिरूढां मुक्तामणिं ज्योतिरकण्ठहारां भाग्याकराभ्यां परमां पवित्रां श्रीकण्ठशिखिर्शोभमानात्रदानसूर्येण कृतानुरूपां पञ्चारवादोद्भुतमोहारां सरस्वतीं प्रणमामि देवी अमलाजयन्त्रां मणिहोतिहारां विहारयन्त्रां विवाहितोवां रक्षाजलां स्फटिकानुरूपां सरस्वतीं प्रणमामि मातः वाक्कामकामयी परमयी पवित्रै स्वरामिनाथै वरदानदक्षै वीरेरमेभिः कतिवेदयुक्तै क्लीव्यपमिश्रैर्यमन्त्रराजः येकेन चैकेन युग्मकेन भाव्यामदैवेन तथैव देशैः कराङ्गलवृत्तिं परमोत्तमेयं निहन्तमापापिजलादकाराः दृढेन वै सुरुकया श्रुत्या विदातृवत्या तदेव वाचः श्रीं क्लीं च इन्यादिगलगोपया च न्यासैर्मेभिः पठितो विदुः द्रव्येण होमात् सकलार्थसिद्धिः सुखं सुखैर्वाकपितिं विमुच्येत् तत्साहचर्येण रमानवा
पितवेदसिद्धि अनर्वाञ्जलिं महिमां विरामप्रतिरामिलोके ज्ञानं जगन् भूतपुरां भूमितो ये जरावयं हन्तवरेषु तथैव आचार्यवयं वदामो जिग्रामसंज्ञाय च तथैव देवाः पश्यामहे लोकमिदं महेति पुरामदाचात्वयं जीवायाः वादं विधामस्तवशक्तियोगां गृहीमहे तत्त्वविदो महेति गच्छामहे तव शक्तिप्रभावात् आनन्दयुक्तास्तवसन्निवेदाम् आत्मापरस्त्वं त्वमेव त्वमेव ऐश्वर्या तत्तमुख्या परापरे देवरापरेव रामेश्वरे चन्द्रमाच्यते तारकाच्यते भूष्यते देवच्यते तेजस्यते वायुश्यते व्योमश्यते सप्तस्यते स्वर्धस्यते रूपञ्चते रसस्यते गन्धस्यते श्रोत्रस्यते त्वाक्ष्यते चक्षुष्यते रगनादते घ्राणस्यते प्राणस्यते अपानस्यते ज्ञानस्यते उदानस्यते समानस्यते नागस्यते कूर्मस्यते क्रूकरस्यते देवदत्तस्यते धनञ्जयस्यते बोधात्मादते आत्मादते अन्तरात्मादते परमात्मादते ज्ञानात्मादते विद्यात्मादते सर्वात्मादते मम चित्तं त्वयैव विनिवेश्यताम् यथा न चास्योनान जीवानाहन्न विष्णुर्न च पार्वतीतः न केवलो नापि सकारितमस्यात्ममेव ज्ञास्याभ्यसिवा भविष्यति कालस्त्वमेवापि जगत्त्रयाणां स्वभवपूर्यादकलात्वमेव त्वमेव विश्वस्य परात्मशक्तिर्नमामि देवादयुगं कृष्णदेवी त्वमेव वाणी निग्रहस्य वेदा त्वं सत्यशक्तिस्ततकाशक्तिः त्वं ब्रह्मविद्यासि परापरेशि त्वं ब्रह्मशक्तिं शरणं प्रपद्ये सूक्तं च वेदं सुभगे सरस्वती प्रातश्रवण्यान्विहे दिवायो परस्थितये श्रद्धया भूतचित्तां देवो ममोक्षस्वासा लभन्ते नाते कुर्वन् नाचरित्रदात्मदा पञ्चदशं लभन्ते तयेव सन्न्यास तयेव पूज्या सर्वत्र सम्मानयुता भवन्ति इदं पुराणं विरजं सुधामये तत्त्वभूतं जगदप्रियाणाः ते प्राप्तवन्तः प्रकटप्रभावां स्वां सर्वयोनिं शरणं प्रपद्ये विश्वमाया विज्ञानया वेदवाण्या सर्वकारस्वरूपया प्रसन्ना देवदेवी देवः पूर्वा सरस्वती आविर्भूतमहादेवी ब्रह्मदोषैकहारिणी वाचवदन्तिकं ब्रह्मानन्दप्रदायकं देवीवाचा वसुकानिकामते ब्रह्मं भुजन्तो या समन्विता प्रेतस्मै वेदा देवा परसन्तोषकारकाः ब्रह्मोपाचा राज्यनामो मनोदेवी गुणपमुद्धर्वदा येन एवावर्ताख्यात् उत्तमो प्रियते मया ततोक्तं जापदेवेति दिव्यं तेजोऽपि दीयताम् येन कार्याणि सिद्ध्यन्ति साधकानां महात्मनः श्रीदेव्युवाचा सर्वदा देवनो देवा कुलधर्मेषु पूजिते शृणं भवतोक्तं या प्रसादाम्ये परन्तप सर्वविद्यप्रतिज्ञास्तु परमानन्ददायकं विनाशोक्तं पडेभ्यस्तु स्तोत्रं सत्तहिरीदित्या मातृगामी सविज्ञायो नरकेपादतत्परः ज्ञापराधेन ब्रह्मज्ञानं गतिं व्रजेत् श्रीर्वाचा एवं प्राप्तो देवी त्रिलोष्णे महासिन्धुमोत्तमा देवी महात्म्ये महासरस्वती नामा देवतार्पणमस्तु वन्दे लक्ष्मीं परशिवमयीं तप्तजां भूरजामां तेजोरूपां कनकवसनं सर्वकोशोज्ज्वलाङ्गीं लीलापूरं कनककलशं हेमवन्ददानाम् आर्यां शक्तिं सर्वजननीं विष्णुवामाकरं ॐ ऋषिर्वाचा भूयश्रुमहाभागा देवी महात्यवत्तमम् अदाद्यङ्गमादाय हरिप्रोमाकरिष्वरु
पितां विश्वयोनिन्द्रणं प्रपद्ये श्रीयत्रमस्ते भूतामहालक्ष्मीं धरणाधराणाम् अनादवाद्यं परमार्थरूपां त्वां विश्वयोनिन्द्रणं प्रपद्ये एकामनेकां जगदाकार्यां कल्याणरूपाय सुबन्धुप्रदां विश्वयोनिन्दरणं प्रपद्ये सर्वश्रिया सर्वजगन्निवासा श्रीमन्महालक्ष्मीपुरादिदेवी शक्तिस्वरूपां शिवस्वरूपां त्वां विश्वयोनिन्दरणं प्रपद्ये कामाभिधात्वा परिवासभूतां हे गुरुमणिमन्मदबीजयुक्ता कलाख्यबीजा परमार्थरज्ञा रमाभिधां कमलादिवासां वैश्वानरश्री सहितेन देवी श्रीमन्त्रराजेन विराजमानः सर्वार्थरात्रिं परमां पवित्रां त्वां विश्वयोनिन्दरणं प्रपद्ये त्रिकोणपञ्चालयोगप्रभावां षट्कोणमिश्रादिसारसंयुताम् अष्टारचक्रादिविधानभूतां त्वां विश्वयोनिन्दरणं प्रपद्ये पुनर्दशाराधुदयेन संयुतां पञ्चालकोणैकतो गृहाञ्च यत्रादिवासामभयत्ररूपां त्वां विश्वयोनिन्दरणं प्रपद्ये संसारितां सर्वगुणैरगम्यां सर्वगुरूपामभिधन्वदैव्यां दैवाक्षरं ज्ञातवतां वरिष्ठां त्वां विश्वयोनिन्दरणं प्रपद्ये सृष्टिस्थितिप्रलयाक्षविजबीजज्ञातं विदावा प्रतिपत्तयेद्वा तयेव रामो निकृष्टमाना विद्याधरायैव यतो भवन्ते प्रकोटयन्त्रं विदरामहे पुण्यां सुपूज्यां परमां सुभाग्यां जपन्ते त्वां विबुधातु खात्रे तयेव पार्वती पतये हर हर महादेव बोलो माता महालक्ष्मी की श्री राजराजेश्वरी माता की कालिकपालिन शूलिन भैरव मातंगी पंचमत्तपुरे स्वादेवी विंध्यवासिनि बाले भुवने बालय चिरम्मा ओम नमः शिवाय उषवाच भूयत्रणवा देवी महात्म्यमत्तं तथा निर्मलादाय शिवस्तोत्रमुदाहरतु दुष्टवाक्यदेव्याभिर्महाकाली महेश्वर वेदवाग्विशुद्धदुर्वाभिर्लोकानाहितकाम्यया शिव उवाच शिवामनन्यां विविधप्रभावां कालीं कलामालिन विश्वपञ्चां कपालखट्वाङ्गधराण्डृमुण्डामालाभिभूषां मृगचर्मभूषां सुदुत्तमां द्वादशवासनस्तां पेशयन्ते दुरारे रक्ताप्रियामान्तमदावघूर्णा कालीं सुरन्यां शरणं प्रपद्ये कामराज कामकलामनिकामराजो मत्त
మంత్రేణ జానేన చరిత్తయశ్చ శుద్ధి సర్వజగన్ నివాదే పంచారయుగ్మం చ వెళ్ళిపోతున్నాం కళాష్టగోణాంతిర భూగ్రహాచ యంత్రే దివంద్రామయంత్రరూపా పంచారయుగ్మం దిగోణయుగ్మం పునశ్చ వజ్రాయుగేన దిద్ధిం కళాష్టగోణాంగిత భూగ్రహాచ యంత్రే దివంద్రామయంత్రాం యంత్రే శ్రీతత్వజమంగళస్థం సంకోచయంత్రనాయకేన స్వామనందేదా భవంతి ఏ సాధగావై కులమార్గదారిణం గుణానువృత్యా పరమా పవిత్రా ते सिद्धमूर्तिं च यथोनगम्यौडावदेवरज भवन्ति गोपा भवन्तमन्त्रेण विधायताङ्गान्यासादिकं भक्तदुभायुक्ता ते किङ्करीकृत्य गृह्णन्ति देवानि च गत्यैर्वधूतयुक्ते वादाविनायन्नवदर्शयामि गायाविनायन्तवपादमन्त्रात्मा विश्वरोपं प्रपचे ये जानदैवं तुमिहाति देवाय पृथिवी तारादयन्ते हकमुदयन्ते अन्तन्तमो ये प्रविशन्तमोडागतर्शनं मातुतरात्मनान्तु ऋषभवाच इति वाक्यन्दवाकन्या परमामृतसंविदं प्रसन्ना भून्महादेवी प्रियतामिप्सुतो ब्रह्म इच्छवाजविदालक्य शम्भोरानन्ददायिनी प्रसन्ना परमाह्लाद सुन्दुतान्तमवायनात् श्रीदेव्युवाच प्रियतामनोमुष्टवृदो जगदुर्लभा हरिवाच ओम प्रियतामनोमुष्टवृदो जगदुर्लभा दासव्यदावयोदवस्दिवदिवदा शिवावाच नकुलाचार्य देवी मातर्मेष्टुदाचर विद्रा देवदेवी देवदूतन्दबलं गुरु ऋषभवाच एवमस्त्योत्पाहि तिस्रो देव्यः सनातन अन्तर्समाप परमाम्बिकास्ता भवतु आददान् दुर्दान् देवान् गौराजवदनं मुदा सन्तोषेन्दु मुहुर्भक्तान् गृहतत्परान् श्रीदेव्युवाच प्रीणतु सुहृदा प्रीतं युक्तं ब्रह्मा विष्णुमहेश्वरा देवे सुक्तमरन्द्रेयं भविष्यतिपरार्थकं देवे सुक्तं विना देवा ये च सप्तसते नरा प्रोष्यतिपरिष्यते शान्तापपदे पदे देवे सुक्तं विना पादो हिरण्ये रोदनं यदा स्तोत्रत्रयेण पूर्णजानेन पूर्णस्तोत्रं भवेदिदो मातर्सप्ततिस्तोत्रं बलहृद्यरोहोच्यदा यां समागम्य देवानां विश्वासो जायते भृदो ऋषभवाच इदवाक्यन्दवाकन्या ब्रह्मा विष्णुगोत्रं फालस्वदिमतो वाच स्तोत्रस्यास्य महामदे తొందరగా టైం ఏకోణమంసర దేవీ సూక్తం సూక్తత్రయం వరదేవతార్పితమస్తు కేశే వింజమయే ముఖే సుదిమయే దంతే ముక్తామయే సల్లాపే సుదామయే హృదయుగే మందారమాలామయే కంఠే శిఖమయే కుశే గిరమయే యానే వరాలే మయే మధ్యే వ్యోమమయే నగాది వసుధాతిత్తే వదేయే వదే వామే కన్నే ప్రవాకం ప్రణయపరిణతం దక్షిణ సూర్యబింబం కంఠే నక్షత్రాహారం పరివికట జటాజూడకై కేతుమాల స్కందే వర్ధోరగేంద్రం ధ్వజైనుగ్రయుతం బ్రహ్మగంగాల భారం సంహారే ధారయంతి మమ హరద భయం భద్రత భద్రకారీ మహమగీతకిం భగవద ప్రోకుల్లనేత్రోహద్వన స్థూలకపాలబాలుడమలం వ్యగ్రాగ్రహంచాంబుజః దంష్ట్రాగోడవిసంకటాస్య కుహరామారక్తనేత్రత్రయీ వందే అమందాభయామహాం భగవతే ప్రత్యంగిరాం భావయే ఏతద్రగ్వదనా ప్రియంగుళికా శ్యామా ప్రియాలాభిని वीरोक्तुङ्गभुजाग्रहारगलिताकारुण्यपूर्णेक्षण एतानर्घविभूषणप्रियकरे प्रत्यद्यवान्मुद्रिका सावन्त्यापकलामुखे जनवशीकारे कृन्मोहिनी निर्निद्रे पकले समुद्रनिलये रौद्रारिवान्मुद्रिके त्रिभुवनत्राणे दरिद्रामये सद्रत्नाकरभूषणज्वलतरे निश्चन्द्रचन्दानिनि
नीहारात्रिसुते निसर्गविजये विजयदुराज्ये नमः शिरोरक्षितो ब्रह्माणे मुखं माहेश्वरी तदा खण्डं रक्षितो कौमारी ऐन्द्रे पादभुजद्वयं चामुण्डेवलिं रक्षयतु वाराहि कडमार्गिणी वैष्णवे पादपादवमे सर्वाङ्गे सुदिवात्मिका ॐ नमः सिद्धिकायै विश्वेश्वरी जगत्तात्रे सुजनमहारागिणी भगवते विष्णारतलां तेजसप्रभः ब्रह्मवाजा स्वाहा त्वं सदा त्वं हिमशक्तारस्परात्मिका त्वमेव रण्यानाभिषे त्वमेव